देवताः रामचंद्रम च वासुदेवा विधानकौ वेदशिवशिवो वेदो वेदध्याये सदाशिव तस्मान्नित्य प्रयोक्तेन वेद एव सदा पठेत् ॐ आनो भद्राः क्रतवो यन्तो विस्पातो दवधासो अपारीता स उद्भिदः स्वस्तेन इन्द्रो वृद्धस्रवाः स्वस्तिनः पोषा विश्ववेदाः स्वस्तिनस्तार्घ्यो अरिष्टानेमिः स्वस्तिनो देवा अवसाकमिह पत्रम् कर्णेभिः शृणुयामदेवाः पत्रम् पस्येमाक्षरवेयजतराः स्तानोर्वस्येमं देवहितं यदायोः शतस्तरदो अन्त्यदेवा यत्रायश्चरायरसन्तनो नो अभयं कुरु षण्णः कुरु भये Heavy cut.